स्वयंभुवा भूतहितेन भूतले समञ्जसज्ञान विभूति चक्षुषा विराजितं येन विधुन्वतात्मा क्षपाकरेणेव गुणोत्करैकरैः प्रजाप्रतिर्यः प्रथमं जिजीविषुः शशास कृष्यादिषु कर्मसु प्रजाः प्रबुद्धतत्त्वः पुनरद्भुतोदयो ममत्वतो निर्विविदे विदाम्बरः विहाय यः सागरवारिवाससं वधूमि वेमां वसुधावधूं सतीं मुमुक्षुरिक्ष्वाकुकुलादिरात्मवान् प्रभु प्रबभ्राज्य सहिष्णुरच्युतः स्वदोषमूलं स्वसमाधितेजसा निनाय यो निर्दयभस्मसात्क्रियां जगाद तत्त्वं जगतेऽर्थिनेञ्जसा बभूव च ब्रह्मपदामृतेश्वरः स विश्वचक्षुर्वृषभोर्चितः सतां समग्रविद्यात्मवपुर्निरञ्जनः पुनातु चेतो मम नाभिनन्दनो जिनोज्जितच्छुल्लकवादिशासनः यस्य प्रभावात्रिदिवच्युतस्य क्रीडास्वपि क्षीवमुखारविन्दः अजेयशक्तिर्भुवि बन्धुवर्गश्चकारनामाजित इत्यबन्ध्यम् अद्यापि यस्याजितशासनस्य सतां प्रणेतुः प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके यः प्रादुरासीत् प्रभुशक्तिभुम्ना भव्याशयालीनकलङ्कशान्त्यै महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान् येन प्रणीतं पृथुधर्मतीर्थं ज्येष्ठं जनः प्राप्य जयन्ति दुःखं गाङ्गं मृदं चन्दनपङ्कशीतं गजप्रवेका इव घर्मतप्ताः स ब्रह्मनिष्ठः सममित्रशत्रुर्विद्या विनिर्वान्तकषाय दोषः लब्धात्मलक्ष्मीरजितो जितात्मा जिनश्रियं मे भगवान् विधत्ताम् त्वं शम्भवः सम्भवतर्षरोगैः सन्तप्यमानस्य जनस्य लोके आसीरिहाकस्मिक एव वैद्यो यथा नातरुजां प्रशान्त्यै अनित्यमत्राणमहं क्रियाभिः प्रसक्तमिथ्याध्यवसाय दोषम् इदं जगज्जन्मजरान्तकार्तं निरञ्जनां शान्तिमजीगमस्त्वम् शतरदोन्मेषचलं हि सौख्यं तृष्णामयाप्यायनमात्रहेतुः तृष्णाभिवृद्धिश्च तपत्यजस्रं तापस्तदायासैतीत्यवादिः बन्धश्च मोक्षश्च तयोश्च हेतु बद्धश्च मुक्तश्च फलं च मुक्तेः स्याद्वादिनो नाथ तवैव युक्तं नैकान्तदृष्टेस्त्वमतोऽसि शास्ता शक्रोऽप्यशक्तस्तव पुण्यकीर्तेः स्तुत्यां प्रवृत्तः किमु मादृशोऽज्ञः तथापि भक्त्या स्तुतपादपद्मो ममार्यदेयाः शिवतातिमुच्चैः गुणाभिनन्दादभिनन्दनो भवान् दयावधुं क्षान्तिसखीमसि श्रियत् समाधितन्त्रस्तदुपोपपत्तये द्वयेन नैर्ग्रन्थ्य गुणेन चायुजत् अचेतने तत्कृतबन्धजेऽपि च ममेदमित्याभिनिवेशिकग्रहात् प्रभङ्गुरेस्थावरणिश्चयेन च क्षतं जगत्तत्त्वमजिग्रहद् भवान् क्षुधादिदुःखप्रतिकारतस्थितिर्न चेन्द्रियार्थप्रभवाल्पसौख्यतः ततो गुणो नास्ति च देहदेहिनो रीतिदमित्तं भगवान् व्यजिज्ञपत् जनोति लोलोप्यनुबन्धदोषतो
भयाद कार्येष्व्यन प्रवर्तते इहाप्यमुत्राप्यनुबंध दोषवित् कथं सुखे संसजतीति चाब्रवीत् सचानुबंधोस्य जनस्य तापकृत् तृषो विवृद्धिः सुखतो न च स्थितिः इति प्रभो लोकहितं यतो मतं ततो भवानेव गतिः सतां मतः अन्वर्त संज्ञः सुमतिर्मुनिस्त्वं स्वयं मतं येन सुयुक्तिनीतं यतश्च शेषेषु मतेषु नास्ति सर्वक्रियाकारक तत्त्वसिद्धिः अनेकमेकं च तदेव तत्त्वं भेदान्वयज्ञानमिदं हि सत्यं मृषोपचारोऽन्यतरस्य लोपे तच्छेषलोपोऽपि ततोऽनुपाख्यम् सतः कथञ्चित् तदसत्त्वशक्तिः खेनास्ति पुष्पं तरुषु प्रसिद्धं सर्वस्वभावच्युतमप्रमाणं स्ववाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वथा नित्यमुदेत्यपैति न च क्रियाकारकमत्र युक्तं नैवासतो जन्म सतो न नाशो दीपस्तमः पुद्गलभावतोऽस्ति विधिर्निषेधश्च कथञ्चिदिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणीतिः सुमतेस्तवेयं मतिप्रवेकस्त्वतोऽस्तु नाथ पद्मप्रभः पद्मपलाशलेश्यः पद्मालयालिङ्गितचारुमूर्तिः बभौ भवान् भव्यपयोरुहाणां पद्माकराणामिव पद्मबन्धुः बभार पद्मां च सरस्वतीं च भवान् पुरस्तात् प्रतिमुक्तिलक्ष्म्याः सरस्वतीमेव समग्रशोभां सर्वज्ञलक्ष्मीं ज्वलितां विमुक्तः शरीररश्मि प्रसर प्रभोस्ते बालार्करश्मिच्छविरादिलेपः नरामराकिरणसभां प्रभावच्छैलस्य पद्माभमणेः स्वसानुम् नभस्थलं पल्लवयन्निवत्वं सहस्रपत्राम्बुजगर्भचारैः पादाम्बुजैः पातितमारदर्पो भूमौ प्रजानां विजहर्थभूत्यै गुणाम्बुदैर्विप्रुषमप्यजस्रं नाखण्डलस्तोतुमलं तवर्षेः प्रागेव मादृक्यमुताति भक्तिर्मां बालमालापयतीदमित्थम् स्वास्थ्यं यदात्यन्तिकमेष पुंसां स्वार्थो न भोगः परिभङ्गुरात्मा तृषोऽनुषङ्गान्न च तापशान्ति रीतिदमाख्यत् भगवान् सुपार्श्वः अजङ्गमं जङ्गमनेययन्त्रं यथा तथा जीवधृतं शरीरं बीभत्सुपूतिक्षयितापकं च स्नेहो वृतात्रेति हितं त्वमाख्यः अलङ्घ्यशक्तिर्भवितव्यतेयं हेतुद्वयाविष्कृतकार्यलिङ्गाः अनीश्वरो जन्तुरहं क्रियार्थः संहत्यकार्येष्विति साध्ववादिः बिभेति मृत्युर्न ततोऽस्ति मोक्षो नित्यं शिवं वाञ्छति नास्य लाभः तथापि बालो भयकामवशो वृथा स्वयं तप्यते इत्यवादिः सर्वस्य तत्त्वस्य भवान् प्रमाता मातेव बालस्य हितानुशास्ता गुणावलोकस्य जनस्य नेता मयापि भक्त्या परिणूयसेद्य चन्द्रप्रभं चन्द्रमरीचिगौरं चन्द्रं द्वितीयं जगतीव कान्तं वन्दे विवन्द्यं महतां ऋषीन्द्रं जिनं जितस्वान्तकषाय बन्धम् यस्याङ्गलक्ष्मी परिवेश भिन्नं तमस्तमोरेरिव रश्मि भिन्नं न नाशबाह्यं बहुमानसं च ध्यानप्रदीपातिशयेन भिन्नम् स्वपक्षसौस्थित्यमदावलिप्ता वाक्सिंहनादैर्विमदा बभूवुः प्रवादिनो यस्य मदार्द्रगण्डा गजायता केशरिणो निनादैः यस्सर्वलोके परमेष्टितायाः
पदं बभूवाद्भुतकर्म तेजाः अनन्तधामाक्षर विश्वचक्षुः समन्तदुःखक्षयशासनश्च सचन्द्रमा भव्यकुमुद्वतीनां विपन्नदोषाभ्रकलङ्कलेपः व्याकोशवाङ्न्यायमयूखमालः पूयात् पवित्रो भगवान् मनो मे एकान्तदृष्टिप्रतिषेधितत्वं प्रमाणसिद्धं तदतत्स्वभावं त्वया प्रणीतं सुविधे स्वधाम्ना नैतत्समालीढपदं त्वदन्यैः तदेव च स्यान्न तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित् नात्यन्तमन्यत्वमनन्यता च विधिर्निषेधश्च च शून्यदोषात् नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धेः न तद्विरुद्धं बहिरन्तरङ्ग निमित्तनैमित्तिकयोगतस्ते अनेकमेकं च पदस्य वाच्यं वृक्षा इति प्रत्ययवत् प्रकृत्या आकाङ्क्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवादः गुणप्रदानार्थमिदं हि वाक्यं जिनस्य ते तद्विषतामपथ्यं ततोऽभिवन्द्यं जगदीश्वराणां ममापि साधुस्तव पादपद्मम् न शीतलाश्चन्दनचन्द्ररश्मयो न गाङ्गमम्भो न च हारयष्टयः यथा मुनेस्ते नगवाक्यरश्मयः क्षमाम्बुगर्भाः शिशिरा विपश्चिताम् सुखाभिलाषा नलदाहमूर्छितं मनो निजं ज्ञानमयामृताम्बुभिः व्यदीध्यपस्त्वं विशदाहमोहितं यथा विषक्मन्त्रगुणैः स्वविग्रहम् स्वजीविते कामसुखे च तृष्णया देवाश्रमार्ता निशिशेरते प्रजाः त्वमार्यनक्तं दिवमप्रमत्तवा न जागरेवात्मविशुद्धवर्त्मनि अपत्यवित्तोत्तरलोकतृष्णया तपस्विनः केचन कर्म कुर्वते भवान् पुनर्जन्म जराजिहासया त्रयीं प्रवृत्तिं समधीरवारुणत् त्वमुत्तमज्योतिरजक्व निवृतः क्व ते परे बुद्धिलबोधवक्षताः ततस्वनिःश्रेयस भावना परैर्बुधप्रवेकैर्जिनशीतलेड्यसे श्रेयाञ्जिनश्रेयसि वर्त्मनीमाः श्रेयः प्रजाः शासदजेयवाक्यः भवांश्चकासे भुवनत्रयेऽस्मिन्नेको यतावीतगणो विवस्वान् विधिर्विषक्तप्रतिषेधरूपः प्रमाणमत्रान्यतरत्प्रधानं गुणोपरो मुख्यनियामहेतुर्न यस्य दृष्टान्तसमर्थनस्ते विवक्षितो मुख्य इतिश्चतिन्यो गुणो विवक्षो न निरात्मकस्ते तथा रिमित्रानुभयादिशक्तिर्द्वयावधिकार्यकरं हि वस्तु दृष्टान्तसिद्धावुभयोर्विवादे साध्यं प्रसिद्ध्यन्न तु तादृगस्ति यत्सर्वथैकान्तनियामि दृष्टं त्वदीयदृष्टिर्विभवत्यशेषे एकान्तदृष्टिप्रतिषेधसिद्धिर्न्यायेषुभिर्मोहरिपुं निरस्य असि स्म कैवल्यविभूतिसम्राट् ततस्त्वमर्हन्नसि मेस्तवार्हः शिवासु पूज्योऽभ्युदयक्रियासु त्वं वासु पूज्यस्त्रिदशेन्द्रपूज्यः मयापि पूज्योऽल्पधिया मुनीन्द्र दीपार्चिषा किं तपनो न पूज्यः न पूजयार्थस्त्वैवीतरागे न निन्दयानाथ विवान्त वैरे तथापि ते पुण्यगुणस्मृतिर्नः पुनातु चित्तं दुरिताञ्जनेभ्यः पूज्यं जिनं त्वार्चयतो जनस्य सावद्यलेशो बहुपुण्यराशौ दोषाय नालं कणिकाविशस्य न दूषिका शीतशिवाम्बुराशौ यद्वस्तु बाह्यं गुणदोषसूतेर्
निमित्तमभ्यन्तरमूलहेतुः अध्यात्मवृत्तस्य तदङ्गभूतमभ्यन्तरं केवलमप्यलं ते बाह्येतरोपाधिसमग्रतेयं कार्येषु ते द्रव्यगतस्वभावः नैवान्यथा मोक्षविधिश्च पुंसां तेनाभिवन्द्यस्त्वं ऋषिर्बुधानाम् य एव नित्यक्षणिकादयो नया मिथो नपेक्षास्व परप्रणाशिनः त एव तत्त्वं विमलस्य ते मुनेः परस्परेक्षास्व परोपकारिणः यथैकशकारकमर्थसिद्धये समीक्षशेषं स्वसहायकारकं तथैव सामान्यविशेषमातृका नयास्तवेष्टा गुणमुख्यकल्पतः परस्परेक्षान्वयभेदलिङ्गतः प्रसिद्धसामान्यविशेषयोस्तव समग्रतास्ति स्वपरावभासकं यथा प्रमाणं भुवि बुद्धिलक्षणम् विशेष्यवाच्यस्य विशेषणं वचो यतो विशेष्यं विनियम्यते च यत् तयोश्च सामान्यमतिप्रसज्यते विवक्षितात् स्यादिति तेन्यवर्जनम् नयास्तव स्यात् पदसत्यलाञ्छिता रसोपविद्धा इव लोहधातवः भवन्त्यभिप्रेतगुणायतस्ततो भवन्तमार्याः प्रणता हितैषिणः अनन्तदोषाशय विग्रहो ग्रहो विसङ्गवान्मोहमयश्चिरं रधि यतो जितस्तत्त्वरुचौ प्रसीदता त्वया ततो भुर्भगवानन्तजित् कषाय नाम्नां द्विषतां प्रमाथिना मशेषयन्नाम भवान् शेषवित् विशोषणं मन्मथ दुर्मदामयं समाधिभैषज्य गुणैर्व्यलीनयत् परिश्रमाम्बुर्भयवीचि मालिनी त्वया स्वतृष्णा सरिदार्यशोषिता असङ्गघर्मार्कगभस्ति तेजसा परं ततो निर्वृतिधाम तावकम् सुरत्वयि श्रीसुभगत्वमश्नुते द्विषंस्त्वयि प्रत्ययवत् प्रलीयते भवानुदासीनतमस्तयोरपि प्रभो परं चित्रमिदं तवेहितम् त्वमिदृशस्तादृश इत्ययं मम प्रलापलेशोऽल्पमतिर्महामुने अशेषमाहात्म्यमनिरयन्नपि शिवाय संस्पर्श इवामृताम्बुधेः धर्मतीर्थमनघं प्रवर्तयन् धर्म इत्यनुमतः सतां भवान् कर्मकक्षमदहत्तपोऽग्निभिः शर्म शाश्वतमवाप शङ्करः देवमानवनिकाय सत्तमयि रेजिषे परिवृतो वृतो बुधैः तारका परिवृतोऽति पुष्कलो व्योमनीव शशलाञ्छनो मलः प्रातिहार्य विभवैः परिष्कृतो देहतोऽपि विरतो भवानभूत् मोक्षमार्गमशीषन्नरामरान् नापि शासनफलैषणातुरः कायवाक्यमनसां प्रवृत्तयो नाभवंस्तव मुनिश्चिकीर्षया नासमीक्ष भवतः प्रवृत्तयो धीरतावकमचिन्त्यमीहितम् मानुषीं प्रकृतिमभ्यतीतवान् देवतास्वपि च देवतायतः तेन नाथ परमासि देवता श्रेयसे जिनवृष प्रसीदनः विधाय रक्षां पर्तप्रजानां राजा चिरं यो प्रतिमप्रतापः व्यधात् पुरस्तात् सत एव शान्तिर्मुनिर्दयामूर्तिरिवाघ शान्तिम् चक्रेण यशत्रुभयङ्करेण जित्वा नृपः सर्वनरेन्द्रचक्रं समाधिचक्रेण पुनर्जिगाय महोदयो दुर्जयमोहचक्रम् राजश्रिया राजसुराजसिंहो रराजयो राजसुभोगतन्त्रः
अर्हन्त्यलक्ष्म्या पुनरात्मतन्त्रो देवासुरोदार सभेरराज यस्मिन्न बुद्राजनिराजचक्रम् मूनोदयादिधिति धर्मचक्रम् पूज्ये मुहुप्राञ्जलिदेवचक्रम् ध्यानोन्मुखे ध्वंसि कृतान्तचक्रम् स्वदोषशान्त्या वीतात्मशान्तिः शान्तिर्विधाता शरणं गतानां भूयात् भवक्लेशभयोपशान्त्यैः शान्तिर्जिनो मे भगवान् शरण्यः कुन्तु प्रभृत्य किल सत्त्वदयैकतानः कुन्तुर्जिनोज्ज्वरजरा मरणोपशान्त्यै त्वं धर्मचक्रमिह वर्तयसि स्म भूत्यै भूत्वा पुराक्षितिपतीश्वरचक्रपाणिः तृष्णार्चिषः परिदहन्ति न शान्तिरासा मिष्टेन्द्रियार्थविभवैः परिवृद्धिरेव स्थित्यैव कायपरितापहरं निमित्त मिथ्यात्मवान् विषयसौख्यपराङ्मुखोऽभूत् बाह्यं तपः परमदुश्चरमाचरन्स्त्व माध्यात्मिकस्य तपसः परिबृंहणार्थम् ध्यानं निरस्य कलुषद्वयमुत्तरस्मिन् ध्यानद्वये ववृतिशेतिशयोपपन्ने उद्वा स्वकर्मकटुकप्रकृतिश्च तस्रो रत्नत्रयातिशयतेजसि जातवीर्यः बभ्राजिषे सकलवेदविधिर्विनेता व्यभ्रेयता वियतिदीप्तरुचिर्विवस्वान् यस्मान्मुनीन्द्र तव लोकपितामहाद्या विद्या विभूतिकणिकामपि नाप्नुवन्ति तस्माद्भवन्तमजमप्रतिमेयमार्याः स्तुत्यं स्तुवन्ति सुधियस्वहितैकतानाः गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्वकथास्तुतिः आनन्त्यात्तिगुणा वक्तुमशक्यास्त्वयि सा कथम् तथापि ते मुनीन्द्रस्य यतो नामापि कीर्तितं पुनातिपुण्यकीर्तिर्नस्ततो ब्रूयाम किञ्चन लक्ष्मी विभव सर्वस्वं मुमुक्षुश्चक्रलाञ्छनं साम्राज्यं सार्वभौमं ते जरतृणमिवाभवत् तव रूपस्य सौन्दर्यं दृष्ट्वा तृप्तिमनापिवान् व्यक्षः शक्रः सहस्राक्षो बभूव बहुविस्मयः मोहरूपो रिपुः पापः कषाय भटसाधनः दृष्टिसम्पदुपेक्षास्त्रैस्त्वया धीरपराजितः कन्दर्पस्योद्धरोद्धर्पस्त्रैलोक्यविजयार्जितः रेपयामास तं धीरे त्वयि प्रतिहतोदयः आयत्यां च तदा त्वे च दुःखयोनिर्दुरुत्तरा तृष्णा नदी त्वयोत्तीर्णा विद्या नावा विविक्तया अन्तःक्रन्दको नॄणां जन्मज्वरसखा सदा त्वामान्तकान्तकं प्राप्य व्यावृत्तः कामकारतः भूषावेशायुधत्यागी विद्यादमदया परं रूपमेव तवाचष्टे धीरदोषविनिग्रहम् समन्ततोऽङ्गभासां ते परिवेशेण भूयसा तमो बाह्यमपाकिर्ण मध्यात्मध्यानतेजसा सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदयः कं न कुर्यात् प्रणम्रं ते सत्त्वं नाथ सचेतनम् तव वागमृतं श्रीमत् सर्वभाषास्वभावकं प्रीणयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि अनेकान्तात्मदृष्टिस्ते सति शून्यो विपर्ययः ततः सर्वं मृषोक्तं स्यात् तदयुक्तं स्वघाततः ये परस्खलितोन्निद्राः स्वदोषेव निमिलिनः
तपस्विनस्ते किं कुर्युरपात्रं त्वन्मतश्रियः। ते तं स्वघातिनं दोषं शमीकर्तुमनीश्वराः तद्विषस्वनो बालास्तत्त्वा वक्तव्यतां श्रिताः। सदेकनित्यवक्तव्यस्तद्विपक्षाश्च येन याः सर्वथेति प्रदुष्यन्ति पुष्यन्ति स्यादितीहते। सर्वथा नियमत्यागी यथा दृष्टमपेक्षकः स्याच्छब्दस्तावकीन्याये नान्येषामात्मविद्विषाम्। अनेकान्तोऽप्यनेकान्तः प्रमाणनयसाधनः अनेकान्तः प्रमाणात्ते तदेकान्तोऽर्पितान्नयात्। इति निरुपमयुक्तिशासनः प्रियहितयोगगुणानुशासनः अरजिनदमतीर्थनायकस्त्वमिव सतां प्रतिबोधनायकः। मतिगुणविभवानुरूपतस्त्वयि वरदागमदृष्टिरूपतः गुणकृशमपि किञ्चनोदितं मम भवताद्दुरितासनोदितम्। यस्य महर्षिः सकलपदार्थप्रत्यवबोधः समजनि साक्षात् सामरमर्त्यं जगदपि सर्वं प्राञ्जलिभूत्वा प्रणिपतति स्म। यस्य च मूर्तिः कनकमयीव स्वस्फुरदाभाकृतपरिवेशा वागपि तत्त्वं कथयितु कामा स्यात्पदपूर्वा रमयति साधुन्। यस्य पुरस्ताद्विगलितमाना न प्रतितीर्थ्या भुवि विवदन्ते भूरपि रम्या प्रतिपदमासिज्जातविकोशाम्बुजमृदुहासा। यस्य समन्ताज्जिनशिशिरांशुः शिष्यकसाधुग्रहविभवोऽभूत् तीर्थमपि स्वं जननसमुद्र त्रासितसत्त्वोत्तरणपथोग्रम्। यस्य च शुक्लं परमतपोऽग्निर्ध्यानमनन्तं दुरितमदाक्षित् तं जिनसिंहं कृतकरणीयं मल्लिमशल्यं शरणमितोऽस्मि। अधिगतमुनिसुव्रतस्थितिर्मुनिवृषभो मुनिसुव्रतो नगः मुनिपरिषदि निर्भवौ भवानुडु परिषत्परिवीतसोमवत्। परिणतशिखिकण्ठरागया कृतमदनिग्रहविग्रहाभया तव जिन तपसः प्रसूतया ग्रहपरिवेशरुचेव शोभितम्। शशिरुचिशुचिशुक्ललोहितं सुरभितरं विरजो निजं वपुः तव शिवमतिविस्मयं चयते यदपि च वाङ्मनसीयमीहितम्। स्थितिजनननिरोधलक्षणं चरमचरं च जगत्प्रतिक्षणम् इति जिन सकलज्ञलाञ्छनं वचनमिदं वदतां वरस्य ते। दुरितमलकलङ्कमष्टकं निरुपमयोगबलेन निर्दहन् अभवद भवसौख्यवान् भवान् भवतु ममापि भवोपशान्तये। स्तुतिस्तोतुः साधोः कुशलपरिणामाय सतदा भवेन्मावास्तुत्यः फलमपि ततस्तस्य च सतः। किमेवं स्वादिन्यज्जगति सुलभे श्रायसपथे स्तुयान्न त्वं विद्वान् सततमभिपूज्यं नमिजिनम्। त्वया धीमन् ब्रह्म प्रणिधिमनसा जन्मनिगलं समूलं निर्भिन्नं त्वमसि विदुषां मोक्षपदवी। त्वयि ज्ञानज्योतिर्विभवकिरणैर्भाति भगवन् न भुवन् कद्योता इव शुचिरवावन्यमतयः।
विधेयं वार्यं चानुभयमुभयं मिश्रमपि तद् विशेषैः प्रत्येकं नियमविषयैश्चापरिमितैः सदान्योन्यापेक्षैः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनय विवक्षेतरवशात् अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्त्यणुरपि च यत्राश्रमविधौ ततस्तत्सिद्ध्यर्थं परमकरुणो ग्रन्थमुभयम् भवानेवात्याख्यन्न च विकृतवेषोपधिरतः वपुर्भूषावेशव्यवधिरहितं शान्तकरणं यतस्ते सञ्चेष्टे स्मरशरविषातङ्कविजयं विना भीमैः हृदयामर्षविलयं ततस्त्वं निर्मोह शरणमसि नः शान्तिनिलय। भगवान ऋषि परम योग दहनहुत कल्मषेन्धनः ज्ञान विपुल किरणैः सकलं प्रतिबुद्ध बुद्ध कमलायते क्षणः हरिवंश केतुरनवद्य विनयदम तीर्थनायकः शील जलधिरभवो विभवस्त्वमरिष्ट नेमिजिन कुंजरोजरः त्रिदशेन्द्रमौलिमणि रत्न विसरोपचुम्बितम् पादयुगलममलं भवतो विकसत्कुशेशयदलारुणोदरम् नखचन्द्ररश्मिकवचाति रुचिरशिखराङ्गुलिस्थलम् स्वार्थनियतमनसः सुधियः प्रणमन्ति मन्त्रमुखरा महर्षयः द्युतिमद्रताङ्गरविबिम्ब किरणजटिलांशुमण्डलः नीलजलदजलराशिवपुः सबन्धुभिर्गरुडकेतुरीश्वरः हलभृच्यते स्वजनभक्ति मुदितहृदयौ जनेश्वरौ धर्मविनयरसिकौ सुतरां चरणारविन्दयुगलं प्रणेमतुः ककुदम्बुवः खचरयोषि दूषितशिखरैरलङ्कृतः मेघपटलपरिवितततस्तव लक्षणानि लिखितानि वज्रिणा वहतीति तीर्थमृषिभिश्च सततमभिगम्य तेद्य च पृथिवितत हृदयैः परितो वृषमूर्जयन्त इति विश्रुतोऽचलः बहिरन्तरप्युभयथा च कर्णमविघाति नार्थकृत् नाथयुगवत्पदखिलं च सदा त्वमिदं तलामलकवद्विवेदितः अत एव ते बुधनुतस्य चरितगुणमद्भुतोदयं न्यायविहितमवधार्य जिने त्वयि सुप्रसन्नमनसः स्थिता वयम् तमालनीलैः सदनुस्तडिद्गुणैः प्रकीर्णभीमाशनिवायुवृष्टिभिः बलाहकेवैरिव शैरुपद्रुतो महामनायो न चचालयो गतः बृहत्पणामण्डलमण्डपेनयम् स्फुरत्तडित्पिङ्गरुचोपसर्गिणम् जुगूहनागोधरणोधराधरम् विरागसन्ध्यातडिदम्बुधो यथा स्वयोगनिस्त्रिं शनिशातधारया निशात्ययो दुर्जयमोहविद्विषम् अवापदार्हन्त्यमचिन्त्यमद्भुतम् त्रिलोकपूजातिशयास्पदं पदम् यमीश्वरं वीक्ष्य विधूतकल्मषम् तपोदनास्तेऽपि तथा बुभूषवः वनौकसस्वश्रमवन्ध्यबुद्धयः शमोपदेशं शरणं प्रपेदिरे स सत्यविद्या तपसां प्रणायकः समग्रधीरुग्रकुलाम्बुरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमित्यापतदृष्टिविभ्रमः कीर्त्या भुवि भासितया
वीरत्वं गुणसमुच्छ्रया भासितया भासोडु सभासितया सोम इव व्योम्नि कुन्द शोभासितया तव जिन शासन विभवो जयति कलावपि गुणानुशासन विभवः दोषक शासन विभवः स्तुवन्ति चैनं प्रभाकृशासन विभवः अनवध्यस्याद्वादस्तव दृष्टेष्टा विरोधतः स्याद्वादः इतरो न स्याद्वादो सद्वितय विरोधान्मुनीश्वरा स्याद्वादः त्वमसि सुरासुरमहितो ग्रन्थिक सत्त्वाशय प्रणामा महितः लोकत्रय परमहितो नावर्ण ज्योतिरुज्ज्वलधामहितः सभ्यानामभिरुचितं ददासि गुणभूषणं श्रियाचारुचितं मग्नं स्वस्यां रुचितं जयसि च मृगलाञ्छनं स्वकान्त्या रुचितम् त्वं जिनगतमदमायस्तव भावानां मुमुक्षुकामदमायः श्रेयान् श्रीमदमायस्त्वया समादेशि सप्रयामदमायः गिरिभित्यवदानवतः श्रीमत इव दन्ति न स्रवद्दानवतः तव शमवादानवतो गतमूर्जितमपगत प्रमादानवतः बहुगुण संपद सकलं परमतमपि मधुरवचन विन्यासकलं नय भक्त्यवतं सकलं तव देवमतं समन्त भद्रं सकलम्।